ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच एकैकशस्ताः कृष्णस्य पुत्रान् दशदशाबलाः अजीजनन्न नवमान् पितुः सर्वात्मसम्पदा गृहादनपगं वीक्ष्य राजपुत्र्योच्युतं स्थितं प्रेष्ठन्यमंसतः स्वन्न तत्तत्त्वविदस्त्रिजः चार्वब्जकोशवदनायत बाहुनेत्रसप्रेमहासरसवीक्षितबल्गुजल्पैः सम्मोहिता भगवतो न मनो विजेतुं स्वैर्विभ्रमैः समशकन्वनिता विभोम्नः स्मायावलोकलवदर्शितभावहारिभ्रूमण्डलप्रहितसौरतमन्त्रशौण्डैः पत्न्यस्तु षोडशसहस्रमनङ्गबाणैर्यस्येन्द्रियं विमथितुं करणैर्न शेकुः इत्थं रमापतिमवाप्य पतिं स्त्रियस्ता ब्रह्मादयोऽपि न विदुः पदवीं यदीयाम् भेजुर्मुदा विरतमेधितयानुरागः सावलोकनवसङ्गमलालसाद्यम् प्रत्युद्गमासनवरार्हणपादशौचताम्बूलविश्रमणबीजनगन्धमाल्यैः केशप्रसारशयनस्तपनोपहार्यैर्दासीशता अपि विभोर्विदधुस्मदास्यम् तासां या दशपुत्राणां कृष्णस्त्रीणां पुरोदिताः अष्टौ महिष्यस्तत्पुत्रान् प्रद्युम्नादीन् गृणामि ते चारुदेष्णः सुदेष्णश्च चारुदेहश्च वीर्यवान् सुचारुश्चारुगुप्तश्च भद्रचारुस्तथा परः चारुचन्द्रो विचारुश्च चारुश्च दशमो हरेः प्रद्युम्न प्रमुखा जाता रुक्मिण्यान्नावमाः पितुः भानुः सुभानुस्वर्भानुः प्रभानुर्भानुमांस्तथा चन्द्रभानुर्बृहद्भानुरतिभानुस्तथाष्टमः श्रीभानुः प्रतिभानुश्च सत्यभामात्मजादश साम्बः सुमित्रः पुरुजिच्छतजिच्च सहस्रजित् विजयश्चित्रकेतुश्च वसुमान् द्रविडः क्रतुः जाम्बवत्याः सुताः ह्येते साम्बाद्याः पितृसम्मताः वीरश्चन्द्रोऽश्वसेनश्च चित्रगुर्वेगवान् वृषः आमः शङ्कुर्वसुः श्रीमान् कुन्तिर्नाग्नजितेः सुताः श्रुतः कविर्वृषो वीरः सुबाहुर्भद्रये कलः शान्तिर्दर्शः पूर्णमासः कालिन्द्याः सोमकोवरः प्रघोषो गात्रवान् सिंहो बलः प्रबलवोर्ध्वगः माद्र्याः पुत्रा महाशक्तिः सह ओजोपराजितः भृको हर्षो निलो गृध्रो वर्धनोन्नादयेव च महाशः पावनो वह्निर्मित्रविन्दात्मजाः क्षुधिः सङ्ग्रामजिद्बृहत्सेनः शूरप्रहरणोरिजित् जयः सुभद्रो भद्राया वाम आयुश्च सत्यकः दीप्तिमांस्ताम्रतप्ताद्यारोहिण्यास्तनया हरेः प्रद्युम्नाच्चानिरुद्धो भूद्रुक्मवत्यां महाबलः पुत्र्यान्तु रुक्मिणो राजन्नाम्ना भोजघटे पुरे एतेषां पुत्रपौत्राश्च बभूवुः कोटिशो नृप मातरः कृष्णजातानां सहस्राणि च षोडश राजोवाच कथं रुक्म्यरिपुत्राय प्रादाद्दुहितरं युधि कृष्णेन परिभूतस्तं हन्तुं रन्ध्रं प्रतीक्षते एतदाख्याहि मे विद्वन्द्विषोर्वैवाहिकं मिथः अनागतमतीतं च वर्तमानमतेन्द्रियं विप्रकृष्टं व्यवहितं सम्यक् पश्यन्ति योगिनः। श्रीशुक उवाच पृतस्वयंवरे साक्षादनङ्गोऽङ्गयुतस्तया
राज्ञः समेतान् निर्जित्य जहारैकरथो युधे यद्यप्यनुस्मरन् वैरं रुक्मी कृष्णावमानितः व्यतरद्भागिनेयाय सुतां कुर्वन् स्वसुप्रियम् रुक्मिण्यास्तनजां राजन् कृतवर्मसुतो बली उपजेमे विशालाक्षीं कन्यां चारुमतीं किल दौहित्रायानिरुद्धाय पौत्रीं रुक्म्यददाद्धरेः रोचनां बद्धवैरोऽपि स्वसुप्रियचिकीर्षया जानन्नधर्मं तद्यौनं स्नेहपाशानुबन्धनः तस्मिन्नभ्युदये राजन् रुक्मिणी रामकेशवौ पुरं भोजघटं जग्मुः साम्बप्रद्युम्नकादयः तस्मिन्निवृत्त उद्वाहे कालिङ्गप्रमुखा नृपाः दृप्तास्ते रुक्मिणं प्रोचुर्बलमक्षैर्विनिर्जय अनक्षज्ञो ह्यजं राजन्नपि तद्व्यसनं महत् इत्युक्तो बलमाहूय तेनाक्षैरुक्म्यदेव्यत 100 रामस्तत्राददेपणम् तन्तु रुक्म्यजयत्तत्र कालिङ्गः प्राह सद्बलम् दन्तान् सन्दर्शयन्नुच्चैर्नामृष्यत्तद्धलायुधः ततो लक्षं रुक्म्यगृह्णाद्ग्लहन् तत्राजयद्बलः जितवानहमित्याह रुक्मीकैतवमाश्रितः मन्युनाक्षुभितः श्रीमान् समुद्र इव पर्वणि जात्यारुणाक्षोतिरुषान्यर्बुदं ग्लहमाददे तञ्चापि जितवान् रामो धर्मेण छलमाश्रितः रुक्मीजितं मया त्रेमे वदन्तु प्राश्निका इति तदा ब्रवीन्नभो वाणी बलेनैव जितो ग्लहः धर्मतो वचनेनैव रुक्मी वदति वै मृषा तामनादृत्य वै दर्भो दुष्टराजन्यचोदितः सङ्कर्षणं परिहसन् बभाषे कालचोदितः नैवाक्षको विदायूयं गोपालावनगोचराः अक्षैर्दीव्यन्ति राजानो बाणैश्च न भवादृशाः रुक्मिणैवमधिक्षिप्तो राजभिश्चोपहासितः क्रुद्धः परिघमुद्यम्य जघ्ने तन्नृम्न संसदे कलिङ्गराजन्तरसा गृहीत्वा 10मे पदे दन्तानपातयत्क्रुद्धो यो हसद्विवृतैर्द्विजैः अन्ये निर्भिन्नबाहूरुशिरसो रुधिरोक्षिताः राजानो दुद्रुवुर्भीता बलेन परिघार्दिताः निहते रुक्मिणिश्यालेनाब्रवीत् साध्वसाधु वा रुक्मिणी बलयो राजन् स्नेहभङ्गभयाद्धरिः ततो निरुद्धं सह सूर्ययावरं रथं समारोप्य ययुः कुशस्थलीम् रामादयो भोजकटाद्दशार्हाः सिद्धाखिलार्था मधुसूदनाश्रयाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 10स्कन्धे उत्तरार्धे अनिरुद्धविवाहे रुक्मिवधो नामैकषष्टितमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द।